सञ्जीवयन्दममितात्मसुखं परेशं ज्ञानं सुधाकलशमेव च सन्धदानं शीदांशुमण्डलगतं स्मरतात्मसंस्थं मूर्ध्निस्थिता तमुदयव सुधां श्रवन्तीं भ्रूमध्यगाच ततयव च तालुसंस्तात् सार्धा च नाभिस्सदनाधरस्थिता च ध्यात्वाभिपूरिततनुर्दुरितं निहन्यात् अज्ञानदुःखभयरोगमहाविषाणी योगोऽयमाशु विनिहन्ति सुखं च दद्यात् उन्मादविभ्रमहरपरतश्च सान्द्रां स्वानन्दमेव पदमापयति स्म नित्यं ध्यात्वैव हस्ततलकं सुमृदं स्रगन्धं देवं च यस्य शिरसि स्वकरं निधाय आवर्तयेन्मनिमिमं स च वीतरोगा पापादपैदि मनसा